श्रीरङ्गनाथ अष्टोत्तरसनामावळि ॐ श्रीरङ्गसायिने नमः ॐ श्रीकान्ताय नमः ॐ श्रीप्रदाय नमः ॐ श्रितवत्सलाय नमः ॐ अनन्ताय नमः ॐ माधवाय नमः ॐ जेत्रे नमः जगन्नाथाय नमः ॐ जगद्गुरवे नमः ॐ सुरवर्याय नमः ॐ सुराराध्याय नमः ॐ सुरराजानुजाय नमः ॐ प्रभवे नमः ॐ हरये नमः ॐ हतारये नमः ॐ विश्वेशाय नमः ॐ शाश्वताय नमः ॐ शभवे नमः ॐ अव्ययाय नमः ॐ भक्तार्तिभञ्जनाय नमः ॐ वाग्मिने नमः ॐ वीराय नमः ॐ विख्यातकीर्तिमते नमः ॐ भास्कराय नमः ॐ शतत्त्वज्ञाय नमः ॐ दैत्यशास्त्रे नमः ॐ अमरेश्वराय नमः ॐ नारायणाय नमः ॐ नरहरये नमः ॐ नीरजाक्षाय नमः ॐ नरप्रियाय नमः ॐ ब्रह्मण्याय नमः ॐ ब्रह्मकृते नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मा य नमः ॐ ब्रह्मपूजिताय नमः ॐ कृष्णाय नमः ॐ कृतज्ञाय नमः ॐ गोविन्दाय नमः ॐ हृषकेशाय नमः ॐ अघनासनाय नमः ॐ विष्णवे नमः ॐ जिष्णवे नमः ॐ जितारातये नमः सज्जनप्रियाय नमः ईश्वराय नमः ॐ त्रिविक्रमाय नमः ॐ त्रिलोकेशाय नमः ॐ त्रय्यर्थाय नमः ॐ त्रिगुणात्मकाय नमः ॐ काकुत्साय नमः ॐ कमला ोरगमर्धनाय नमः ॐ कालाम्बुदश्यामलाङ्गाय नमः ॐ केशवाय नमः ॐ क्लेशनाशनाय नमः ॐ केशिप्रभञ्जनाय नमः ॐ कान्ताय नमः ॐ नन्दसूनवे नमः ॐ अरिन्दमाय नमः ॐ रुक्मिणीवल्लभाय नमः वामनाय नमः ॐ मधुसूदनाय नमः ॐ पूताय नमः ॐ पुण्यजनध्वंसिने नमः ॐ पुण्यश्लोकशिखामणये नमः ॐ आदिमूर्तये नमः ॐ दयामूर्तये नमः ॐ शान्तमूर्तये नमः ॐ अमूर्तिमते नमः ॐ परस्मै ब्रह्मणे नमः ॐ परस्मै धाम्ने नमः ॐ पावनाय नमः ॐ पवनाय नमः ॐ विभवे नमः ॐ चन्द्राय नमः ॐ न्दोमयाय नमः ॐ रामाय नमः संसाराम्बुदितारकाय नमः ॐ आदितेयाय नमः ॐ अच्युताय नमः ॐ भानवे नमः ॐ शङ्कराय नमः ॐ शिवाय नमः ॐ नमःताय नमः ॐ महेश्वराय नमः ॐ महायोगिने नमः य नमः ॐ नमः ॐ दुर्जनध्वंसकाय नमः ॐ अशेषसज्जनोपासत्फलाय नमः ॐ पक्षीन्द्रवाहनाय नमः ॐ अक्षोभ्याय नमः ॐ क्षीराब्धिसयनाय नमः ॐ विधवे नमः ॐ जनार्दनाय नमः ॐ जगद्धेतवे नमः ॐ जितमन्मथविग्रहाय नमः ॐ चक्रपाणये नमः ॐ शङ्खधारिणे नमः ॐ सारङ्गिणे नमः ॐ खड्गिने नमः ॐ गदाधराय नमः इति श्री अष्टोत्तरसतनामावलिः